ઓમ ગંગનપતે નમો નમઃ। નમસ્કાર મિત્રો, સુખકર્તા ચેનલમાં આપ સૌનું સ્વાગત છે। મિત્રો, આજે આપણે આ વિડીયોમાં શ્રી પુરુષોત્તમ સહસ્ત્ર નામાવલીનું શ્રવણ અને પઠન કરીશું। તો ચાલો, પ્રથમ સ્કંદ નામાની। શ્રી કૃષ્ણાય નમઃ, સચ્ચિદાનંદાય નમઃ, નિત્યલીલા વિનોદ કૃતે નમઃ, સર્વાગમ વિનોદિને નમઃ, લક્ષ્મીશાય નમઃ, પુરુષોત્તમાય નમઃ, આદિકાલાય નમઃ, સર્વકાલાય નમઃ, કાલાત્મને નમઃ, માયયાવૃત્તાય નમઃ, ભક્તોદ્વાર પ્રયત્નાત્મને નમઃ, જગત્કર્તે નમઃ, જગન્માયાય નમઃ, નામલીલાપરાય નમઃ, વિષ્ણુએ નમઃ, વ્યાસાત્મને નમઃ, શુકમોક્ષદાય નમઃ, વ્યાપિને નમઃ, વૈકુંઠદાત્રે નમઃ, શ્રીમદ ભાગવતાંગમાય નમઃ, શુકવાગમૃતાબ્ધિ નંદવે નમઃ, શૌનકાદ્યખિલેષ્ટદાય નમઃ, ભક્તિપ્રવર્તકાય નમઃ, તાત્રે નમઃ, વ્યાસચિંતાવિનાશકાય નમઃ, સર્વસિદ્ધાંતવાગાત્મને નમઃ, નારાધ્યખિલેષ્ટદાય નમઃ, અંતરાત્મને નમઃ, ધ્યાનગમ્યાય નમઃ, ભક્તિરત્નપ્રદાયકાય નમઃ, મુક્તોપસૃપ્યાય નમઃ, પૂર્ણાત્મને નમઃ, મુક્તાનાં રતિવર્ધનાય નમઃ, ભક્તાય કનિરતાય નમઃ, દ્રોણાસ્ત્ર વિનિવાસકાય નમઃ, ભક્તસ્મય પ્રણેત્રે નમઃ, ભક્તવક્રપરિપાલકાય નમઃ, બ્રહ્મણ્યદેવાય નમઃ, ધર્માત્મને નમઃ, ભક્તાનાં પરીક્ષકાય નમઃ, આસન્નહિતકર્ત્રે નમઃ, માયાહિતકરાય નમઃ, પ્રભવે નમઃ, ઉત્તરાપ્રાણદાત્રે નમઃ, બ્રહ્માસ્ત્ર વિનિવારકાય નમઃ, સર્વત્ર પાંડવતત્પતये નમઃ, પરીક્ષિચ્છુદ્ધિકારણકાય નમઃ, સર્વવેદેષુ ગૂઢાત્મને નમઃ, ભક્તહૃદય ડગમાય નમઃ, કુંતીસ્તુત્યાય નમઃ, પ્રસન્નાત્મને નમઃ, પરામદભૂતકાર્યકૃતે નમઃ, ભીષ્મમુક્તિપ્રદાય નમઃ, સ્વામિને નમઃ, ભક્તમોહનિવારકાય નમઃ, સર્વાવસ્થાસુસંસેવ્યાય નમઃ, સમાય નમઃ, સુખહિતપ્રદાય નમઃ, કૃતકૃત્યાય નમઃ, સર્વસાક્ષિને નમઃ, ભક્તશ્રીરતિવર્ધનાય નમઃ, સર્વસૌભાગ્યનિલયાય નમઃ, પરમાશ્ચર્યરૂપધૃષે નમઃ, અનન્યપુરુષસ્વામિને નમઃ, દ્વારકાભોગ્યભાજનાય નમઃ, બીજસંસ્કારકર્ત્રે નમઃ, પરીક્ષિજ્ઞાનપોષકાય નમઃ, સર્વત્ર પૂર્ણગુણકાય નમઃ, સર્વભૂષણભૂષિતાય નમઃ, સર્વલક્ષણદાત્રે નમઃ, ધૃતરાષ્ટ્રવિમુક્તિદાય નમઃ, નિત્યસન્માર્ગ રક્ષકાય નમઃ, વિદુરપ્રીતિપૂરકાય નમઃ, લીલવ્યામોહકર્ત્રે નમઃ, કાલધર્મ પ્રવર્તકાય નમઃ, પાંડવાનાં મોક્ષદાત્રે નમઃ, પરીક્ષભ્યગ્વર્ધનાય નમઃ, કલિનિગ્રહકર્ત્રે નમઃ, ધર્માદીનાં પોષકાય નમઃ, સત્સંગજ્ઞાન હેતવે નમઃ, શ્રીમદ્ભાગવતકારણાય નમઃ, પ્રકૃતષ્ટમાર્ગાય નમઃ, સકલાગમયઃ શ્રોતવ્યાય નમઃ, શુદ્ધે ભાવ કીર્તિતવ્યાય નમઃ, આત્મવિત્તમયઃ સ્મર્તવ્યાય નમઃ, અનેકમાર્ગકર્ત્રે નમઃ, નાનાવિધગતિપ્રદાય નમઃ, પુરુષાર્થ નમઃ, સકલાધારાય નમઃ, સત્વે કનિલયાત્મભુવે નમઃ, સર્વોધ્યાયાય નમઃ, યોગગમ્યાય નમઃ, ભક્તિગ્રાહ્યાય નમઃ, સુરપ્રિયાય નમઃ, જન્માદિસાર્થકકૃત્યે નમઃ, લીલાકર્ત્રે નમઃ, સતાપતયે નમઃ, અધિકર્ત્રે નમઃ, તત્વકર્ત્રે નમઃ। विशारदाय नमः। नानावतारकर्त्रे नमः। ब्रह्माविर्भावकारणाय नमः। दशलीलाविनोदिने नमः। नानासृष्टिप्रवर्तकाय नमः। अनेककल्पकर्त्रे नमः। सर्वदोषविविजिताय नमः। वैराग्यहेतवे नमः। तीर्थात्मने नमः। सर्वतीर्थफलप्रदाय नमः। तीर्थशुद्धे कनिलाय नमः। स्वमार्गपरिपोषकाय नमः। तीर्थकिताय नमः। भक्तगम्याय नमः। भक्तानुशयकार्यकृते नमः। भक्ततुल्याय नमः। सर्वतुल्याय नमः। स्वेच्छा सर्वप्रवर्तकाय नमः। गुणातीताय नमः। अनवद्यात्मने नमः। सर्गलीलाप्रवर्तकाय नमः। साक्षात् सर्वजगत्कर्त्रे नमः। महादाक्षिक्षा प्रवर्तकाय नमः। मायाप्रवर्तकाय नमः। साक्षिणे नमः। मायारतिविविध्रणाय नमः। आकाशत्वने नमः। चतुर्मूर्तये नमः। चतुर्धामतिभावनाय नमः। रजप्रवर्तकाय नमः। ब्राह्मणे नमः। मरीच्यादिपितामहाय नमः। वेदकर्त्रे नमः। यज्ञकर्त्रे नमः। सर्वकर्त्रे नमः। अमितात्मकाय नमः। अनेकसृष्टिकर्त्रे नमः। दशाधासृष्टिकारकाय नमः। यज्ञडगाय नमः। भूधराय नमः। भूमिपालकाय नमः। सेतवे नमः। विदरणाय नमः। यत्राय नमः। हिरण्याक्षातकाय नमः। सुराय नमः। दिशिष्यपकामौकहेतवे नमः। सृष्टिप्रवर्तकाय नमः। देवाभयप्रदात्रे नमः। वैकुण्ठाधिपतये नमः। महते नमः। सग्रगर्वप्रहारिणे नमः। सनकाद्यखिलर्थदाय नमः। सर्वशासनकर्त्रे नमः। भक्ततुल्याहवप्रदाय नमः। काललक्षणहेतवे नमः। सर्वार्थज्ञानप्रकाय नमः। पराय नमः। भक्तोन्तिकराय नमः। सर्वप्रकारसुखदायकाय नमः। नानायुद्धप्रहरणाय नमः। ब्रह्माशापविमोचकाय नमः। सृष्टिसग्रेसनेत्रे नमः। गुणसृष्टिप्रवर्तकाय नमः। कर्दमोष्टप्रदात्रे नमः। देहहुत्यखिलार्थदाय नमः। शुक्लनारायणाय नमः। सत्यकालधर्मप्रवर्तकाय नमः। ज्ञानावताराय नमः। शान्तात्मने नमः। कपिलाय नमः। कालनाशक्य नमः। त्रिगुणाधिपतये नमः। षाडसङ्ख्यशस्त्रेकर्त्रे नमः। विशारदाय नमः। सर्गदूषणहारिणे नमः। पुष्टिमोक्षप्रवर्तकाय नमः। लौकिकानन्ददात्रे नमः। ब्रह्मानन्दप्रवर्तकाय नमः। भक्तिसिद्धान्तवक्त्रे नमः। सगुणज्ञानदीपकाय नमः। आत्मप्रदाय नमः। पूर्णकामाय नमः। योगात्मने नमः। योगभाविताय नमः। जीवन्मुक्तिप्रदाय नमः। श्रीमन्त नमः। अन्यन्यभक्तिप्रवर्तकाय नमः। कालसामर्थ्यदात्रे नमः। कालदोषनिवारकाय नमः। गर्भोत्तम ज्ञानदात्रे नमः। कर्ममार्गनियामकाय नमः। सर्वमार्गनिराकर्त्रे नमः। भक्तितं गेरपोषक्य नमः। सिद्धहेतवे नमः। सर्वहेतवे नमः। सर्वाश्चककारणाय नमः। चेतनाचेतनपतये नमः। समुद्रपरिपूजिताय नमः। सांख्याचार्यस्तुताय नमः। सिद्धपूजिताय नमः। सर्वपूजिताय नमः। विसर्गकर्त्रे नमः। सर्वेशाय नमः। कोटिसूर्यसमप्रभाय नमः। अनन्तगुणगम्भीराय नमः। महापुरुषपूजिताय नमः। अनन्तसुखदात्रे नमः। ब्रह्मकोटिप्रजपतये नमः। सुधकोटिस्वास्थ्यहेतवे नमः। कामदुहे नमः। कोटिकामदाय नमः। समुद्रकोटिगम्भीराय नमः। तीर्थकोटिसमारुह्याय नमः। सुमेरुकोटिनिष्कम्पाय नमः। कोटिब्रह्माण्डविग्रहाय नमः। कोट्यश्वमेघपापदनाय नमः। वायुकोटिमहाबलाय नमः। कोटीन्दुजगदादिज्ञे नमः। शिवकोटिप्रसादकृते नमः। सर्वसद्गुणमहात्म्येय नमः। सर्वसद्गुणभाजनाय नमः। मन्वादिप्रेरकाय नमः। धर्मय नमः। यज्ञनारायणाय नमः। आकृतिसूनवे नमः। देवेन्द्राय नमः। रुचिजन्मन नमः। अभयप्रदाय नमः। दक्षिणापतये नमः। ओजस्विने नमः। क्रियाशक्तनये नमः। परायणाय नमः। दत्तात्रेयाय नमः। योगपतये नमः। योगमार्गप्रवर्तकाय नमः। अनुसयगर्भरत्नाय नमः। ऋषिवंशविवर्धनाय नमः। गुणत्रयविभागज्ञाय नमः। चतुर्वग्रविशारदाय नमः। नारायणाय नमः। सर्वसुत्वे नमः। मणिपुण्ययशस्कराय नमः। सहस्रकवचच्छेदिने नमः। तपसाराय नमः। नरेप्रियाय नमः। विश्वनन्दप्रदाय नमः। कर्मसाक्षिणे नमः। भारतपूजिताय नमः। अनन्तातभूतमाहात्म्याय नमः। बधिस्थानभूषणाय नमः। जितकामाय नमः। जितक्रोधाय नमः। जितषड्गाय नमः। जितेन्द्रियाय नमः। उर्वशीप्रभवाय नमः। सर्वसुखदायिने नमः। स्थितिप्रदाय नमः। अमानिने नमः। मानदाय नमः। गोप्त्रे नमः। भवच्छात्रबोधकाय नमः। ब्रह्मादिन्ध्याय नमः। हसाय नमः। श्रिये नमः। मायावैभवकारणाय नमः। विधिध्वान्तसर्गात्मने नमः। विश्वपूरणतत्पराय नमः। यज्ञजीवनहेतवे नमः। यज्ञस्वामिने नमः। इष्टबोधकाय नमः। नानासिद्धान्तगम्याय नमः। सप्ततन्तवे नमः। षड्गुणाय नमः। प्रतिसर्गजगत्कर्त्रे नमः। नानालीलाविशारदाय नमः। ध्रुवप्रियाय नमः। ध्रुवस्वामिने नमः। चिन्तिताधिकदायकाय नमः। दुर्लभानन्तफलदाय नमः। दयानिधये नमः। अमित्रघ्ने नमः। अड्गस्वामिने नमः। कृपासराय नमः। वेन्याय नमः। भूमिविवामनाय नमः। भूमिदोग्धे नमः। प्रजाप्राणपालनैकपरायण नमः। यशोदत्रे नमः। ज्ञानदात्रे नमः। सर्वधर्मप्रदर्शकाय नमः। पुब्जनाय नमः। जगन्मित्राय नमः। विसर्गान्तप्रदर्शकाय नमः। प्रक्षेतसाम्पतये नमः। चित्रभक्तिहेतवे नमः। जनार्दनाय नमः। स्मृतिहेतवे नमः। ब्राह्मभावसायुज्यधिप्रदाय नमः। शुभाय नमः। विजयिने नमः। स्थितिलीलाब्धये नमः। अच्युताय नमः। विजयप्रदाय नमः। स्वसामर्थ्यप्रदाय नमः। भक्तकीर्तिहेतवे नमः। अधोक्षजाय नमः। प्रियव्रतप्रियस्वामिने नमः। स्वेच्छावादविशारदाय नमः। षड्गम्याय नमः। स्वप्रकाशाय नमः। सर्वाड्गाविवर्जिताय नमः। इच्छायां समयादाय नमः। त्यागमात्रे फलम्भनाय नमः। अचिन्त्यकार्यकर्त्रे नमः। तर्कागोचरकार्यकृते नमः। षडङ्गाररसमर्यादाय नमः। अग्निध्रसभाजनाय नमः। नाभीष्टपूरकाय नमः। कर्ममर्यादादर्शनोत्सुकाय नमः। सर्वरूपाय नमः। अद्भुततमाय नमः। मर्यादापुरुषोत्तमाय नमः। सर्वरूपेषु सत्यात्मने नमः। कालसाक्षिणे नमः। शशिप्रभाय नमः। मेरुदेवीव्रतफलाय नमः। वृषभाय नमः। भगलक्षणाय नमः। जगत्सन्तपरकाय नमः। मेघरूपिणे नमः। देवेन्द्रदर्पघ्ने नमः। जयन्तीपतये नमः। अत्यन्तप्रमाणशेषलौकिकाय नमः। शतधाव्यस्तभूतात्मने नमः। शतानन्दाय नमः। गुणप्रसवे नमः। वैश्वोत्पादनपराय नमः। सर्वधर्मोपदेशकाय नमः। परहंसक्रियागोप्त्र नमः। योगचर्याप्रदर्शकाय नमः। चतुर्थाश्रमनिर्देशकाय। त्रिनेत्रे नमः। सदानन्दशरीरवते नमः। प्रशित्रान्यधर्माय नमः। भरतस्वामिने नमः। अपारकृते नमः। यथावत्कर्मकर्त्रे नमः। षडगानिष्टप्रदर्शकाय नमः। अवश्यकपूर्णजन्मकर्ममार्गप्रदर्शकाय नमः। यज्ञरूपमृगाय नमः। शान्ताय नमः। सहिष्णवे नमः। सत्परक्रमाय नमः। रहुगण गतिज्ञाय नमः। रहुगण विमोचकाय नमः। भवाटवीतत्त्ववक्त्रे नमः। बहिर्मुखहितेरताय नमः। गयस्वामिने नमः। स्थानवशकर्त्रे नमः। स्थानविभेदकृते नमः। पुरुषावयवाय नमः। भूमिविशेषविनिरूपकाय नमः। जम्बुद्धापपतये नमः। मेरुनाभिपभूद्ररुहास्रवाय नमः। नानाविभूतिलीलाढयाय नमः। गड्गोत्पत्तिनिदानकृते नमः। गड्गामाहात्म्यहेतवे नमः। गडगुरूपाय नमः। अतिगूढकृते नमः। वैकुण्ठदेरहेत्वम्बुजम्मकृते नमः। सर्वपावनाय नमः। शिवस्वामिने नमः। शिवोपास्याय नमः। गूढाय नमः। सङ्कर्षणात्मकाय नमः। स्थानरक्षार्थमत्स्यादिरूपाय नमः। सर्वैकपूजिताय नमः। उपास्यनानारूपात्मने नमः। ज्योतिरूपाय नमः। गतिप्रदाय नमः। सूर्यनारायणाय नमः। वेदकान्तये नमः। उज्ज्वलवेशघृष्णे नमः। हंसाय नमः। अन्तरिक्षगमनाय नमः। सर्वप्रसवकारणाय नमः। आनन्दकर्त्रे नमः। वसुदेवाय नमः। बुधाय नमः। वाक्पतये नमः। उज्ज्वलाय नमः। कलात्मने नमः। कालकल्पाय नमः। कालच्छेदकृते नमः। उत्तमाय नमः। वेदकान्ताय नमः। बुधाय नमः। आदिदैविकरूपघुषे नमः। अनन्तसुखभोगाढ्याय नमः। विवरैश्वर्यभजनाय नमः। सङ्कर्षणाय नमः। दैत्यपतये नमः। सर्वाधाराय नमः। बृहद्वपुषे नमः। अनन्तनरकच्छेदिने नमः। स्मृतिमात्रतिनाशनाय नमः। सर्वाग्रगृहत्रे नमः। मर्यादाभिन्नाशास्त्रकृति नमः। कलान्तकभषच्छेदिने नमः। नामसामर्थ्यरूपधुषे नमः। उद्धारणर्ह गोप्तत्मने नमः। नामादिप्रेरकोत्तमाय नमः। अजामिलमहादुष्टमोचकाय नमः। अधविमोचकाय नमः। धर्मवक्त्रे नमः। अखिलष्टवक्त्रे नमः। विष्णुधर्मस्वरूपधुषे नमः। सन्मार्गप्रेरकाय नमः। धत्रे नमः। त्यागहेतवे नमः। अधोक्षजाय नमः। वैकुण्ठपुरनेत्रे नमः। दाससंवृद्धिकारकाय नमः। दक्षप्रसादकृते नमः। हंसगुह्यस्तुतिविभन्नाय नमः। स्वाभिप्रायप्रवक्त्रे नमः। मुक्तजीवप्रसूतिकृते नमः। नारदप्रेरणात्मने नमः। हर्षस्वब्रह्मभावनाय नमः। शबलाश्वहिताय नमः। गूढवाक्यार्थज्ञापनक्षमाय नमः। गूढार्थज्ञापनाय नमः। सर्वमोक्षानन्दप्रतिष्ठाय नमः। पुष्टिप्ररोहहेतवे नमः। दासैकज्ञानहृदयगताय नमः। शान्तिकर्त्रे नमः। सुहितकृते नमः। स्त्रीप्रसवे नमः। विश्वरूपेष्टदेवताय नमः। कवाचात्मने नमः। पालनात्मने नमः। वर्मोपचितिकारणाय नमः। विश्वरूपाशिरच्छेदिने नमः। त्वाष्टयज्ञविनाशकाय नमः। वृत्रस्त्रोमिने नमः। वृत्रगम्याय नमः। वृत्रव्रतपारायणाय नमः। वृत्तकीर्तये नमः। वृक्षमोक्षाय नमः। मधवत्प्राणरक्षाय नमः। अश्वमेघहविर्भोक्त्रे नमः। देवेन्द्रामिवनाशक्य नमः। संसारमोचकाय नमः। चित्रकेतुबोधनतत्पराय नमः। मन्त्रसिद्धये नमः। सिद्धहेतवे नमः। सुसिद्धफलदायकाय नमः। महादेवतिलकग्रे नमः। भक्तपूर्वार्थनाशकाय नमः। देवब्राह्मणविद्वेषवैमुख्यज्ञापकाय नमः। शिवाय नमः। आदित्याय नमः। दैत्यराजाय नमः। मरुत्यतये नमः, अचिन्त्यकृते नमः, मरुतभेदकृते नमः, त्रात्रे नमः, व्रतात्मने नमः, पुं प्रसूतिकृते नमः, कर्मात्मने नमः, वासनात्मने नमः, उतिलीलापराणाय नमः, समदैत्यसुराय नमः, स्वात्मने नमः, वैषम्यज्ञानसंश्रयाय नमः, देवाद्युपाधिरहिताय नमः, सर्वज्ञाय नमः, सर्वहेतुविदे नमः, ब्रह्मवाक्स्थापनपराय नमः, स्वजन्मावधिकृते नमः, सदसद्दासनाहेतवे नमः, त्रिसत्याय नमः, भक्तमोचकाय नमः, हिरण्यकशिपुषेयिने नमः, प्रविष्टात्मने नमः, अतिभीषणाय नमः, शान्तिज्ञानदिहेतवे नमः, प्रह्लादोत्पत्तिकारणाय नमः, दैत्यसिद्धन्तसत्कर्त्रे नमः, तपःसाराय नमः, उदारधिये नमः, दैत्यहेतुप्रकटनाय नमः, भक्तिचिह्नप्रकाशकाय नमः, सद्रेशहेतवे नमः, सद्रेशवासनात्मने नमः, निरन्तराय नमः, नैष्ठूयसीम्ने नमः, प्रह्लादवत्सलाय नमः, सङ्गदोषघ्ने नमः, महातुभवाय नमः, साकाराय नमः, सर्वाकाराय नमः, प्रमाणभुवे नमः, स्तम्भप्रसूतये नमः, नृहस्ये नमः, नृसिंहाय नमः, भीमविक्रमाय नमः, विकाटास्याय नमः, ललज्जिह्वाय नमः, नखशस्त्राय नमः, जवोत्कटाय नमः, हिरण्यकशिपुच्छेदिने नमः, क्रूरदैत्यविनाशकाय नमः, सिंहासनस्थाय नमः, क्रोधात्मने नमः, लक्ष्मीभयविवर्धनाय नमः, बृहद्यन्तभयभुवे नमः, अपूर्वाचिन्त्यरूपघृषे नमः, भक्तथैक्षान्तहृदयाय नमः, भक्तस्तुत्याय नमः, स्तुतिप्रियाय नमः, भक्तगालिटगणोद्घुटक्रोधपूज्याय नमः, प्रशान्तधिये नमः, स्मृतिमात्रभयत्रात्रे नमः, ब्रह्मबुद्धिप्रदायकाय नमः, गोरूपधारिणे नमः, अमृतपे नमः, शिवकीर्तिविवर्धनाय नमः, धर्मात्मने नमः, सर्वकर्मात्मने नमः, विशेषात्मने नमः, आश्रमप्रभवे नमः, संसारमग्नशोधत्रे नमः, सन्मार्गखिलतत्त्ववाचे नमः, अचरात्मने नमः, सदाचाराय नमः, मचन्तरविभावनाय नमः, स्मृत्यशेषाशुभहराय नमः, गजेन्द्रस्मृतिकारणाय नमः, जातिस्मरणहेत्वे कपूजाभक्तिस्वरूपादाय नमः, यज्ञाय नमः, भययान्मुनुपात्रे नमः, सत्यसेनाय नमः, दृष्टधातिने नमः, हस्ये नमः, गजविमोचकाय नमः, वैकुण्ठाय नमः, लोककर्त्रे नमः, अजिताय नमः, अमृतकारणाय नमः, उरुक्रमाय नमः, भूमिहत्रे नमः, सर्वभौमाय नमः, बलिप्रियाय नमः, विभवे नमः, सर्वहितकात्मने नमः, विश्वकसेनाय नमः, शिवप्रियाय नमः, धर्मसेतपे नमः, लोकदूतये नमः, सुधर्मान्तपालकाय नमः, उपहत्रे नमः, बृहद्भानवे नमः, क्रियापतये नमः, चतुर्दशप्रमणात्मने नमः, धर्माय नमः, मन्वाधिबोधकाय नमः, लक्ष्मीभोगोकनिलयाय नमः, देवमन्त्रप्रदायकाय नमः, दैत्यव्यामोहकाय नमः, साक्षाद्गरुडस्कन्धसंश्राय नमः, लीलामन्दधारिणे नमः, दैत्यवासुकीपूजिताय नमः, समुद्रोमन्थनायत्ताय नमः, अविघ्नकर्त्रे नमः, स्ववाक्यकृते नमः, आदिकुमार्य नमः, पवित्रात्मने नमः, मन्दारघर्षणोत्सुकाय नमः, श्वाससेजाब्धिलविर्चये नमः, कल्पान्तवधिकार्यकृते नमः, चतुर्दशमहारत्नाय नमः, चतुर्दशमहारत्नाय नमः, लक्ष्मीसौभाग्यवर्धनाय नमः, धन्वन्तराय नमः, सुधाहस्ताय नमः, यज्ञभोक्त्रे नमः, आर्तिनाशनाय नमः, आयुर्वेदप्रणेत्रे नमः। देवदैत्याखिलचिन्ताय नमः। बुद्धिव्यमोहकाय नमः। देवकार्यसाधनतत्पराय नमः। मायाय स्त्रीरूपाय नमः। वक्त्रे नमः। दैत्यः करणप्रियाय नमः। पायितामृतदेवांशाय नमः। युद्धहेतुस्मृतिप्रदाय नमः। सुमालीमालीवधकृते नमः। माल्यवत्प्राणहारकाय नमः। मालनेमिशिरच्छेदिने नमः। दैत्याय ज्ञानविनाशकाय नमः। इन्द्रसामर्थ्यदात्रे नमः। दैत्याशेषस्थितिप्रियाय नमः। शिवव्योमहाकाय नमः। मायिने नमः। भृगुमन्त्रस्वशक्तिदाय नमः। बलिजीवनकर्त्रे नमः। स्वर्गहेतवे नमः। व्रताचिन्ताय नमः। आदित्यनन्दकर्त्रे नमः। कश्यपादितिसम्भवाय नमः। उपेन्द्राय नमः। इन्द्रावरजाय नमः। वामनब्रह्मरूपघुषे नमः। ब्रह्मादिसेवितवपुषे नमः। यज्ञपावनतत्पराय नमः। याच्ञोपदेशकर्त्रे नमः। शापिताशेषसंस्थितये नमः। सत्यार्थप्रेरकाय नमः। स्वहग्रे नमः। गर्गविनाशकाय नमः। त्रिविक्रमाय नमः। त्रिलोकात्मने नमः। विश्वमूर्तये नमः। पृथुश्रवसे नमः। पाशबदुबलये नमः। सर्वहैत्वपक्षोमर्दकाय नमः। सुतलस्थापितबलये नमः। स्वर्गाधिकसुखप्रदाय नमः। कर्मसम्पूर्तिकर्त्रे नमः। स्वर्गसंस्थापितामराय नमः। ज्ञानविविधवर्मात्मने नमः। महामीनाय नमः। अरिधसंस्राय नमः। सत्यव्रतप्रियाय नमः। गोप्त्रे नमः। मत्स्यमूर्तये नमः। धृतश्रुते नमः। मत्स्यमूर्ति धृतश्रुतये नमः। षडङ्गबद्धधृतशोणये नमः। सर्वार्थज्ञापकाय नमः। गुरव नमः। ईशसेवकलीलात्मने नमः। सूर्यवंशप्रवर्तकाय नमः। सोमवंशोद्गमवर्काय नमः। मनुपुत्रमतिप्रदाय नमः। अम्बरीप्रियाय नमः। साधवे नमः। दुर्वागोवर्षनाशकाय नमः। ब्रह्मशापोपहर्त्रे नमः। भक्तिकीर्तिवर्धनाय नमः। इक्ष्वाकुवंशजनकाय नमः। सगराद्यखिलार्थदाय नमः। भगीरथमहायज्ञाय नमः। गङ्गाधौताधिपङ्कजाय नमः। ब्रह्मस्वामिने नमः। शिवस्वामिने नमः। सगरात्मजमुक्तिदाय नमः। हटुवांशमोक्षहेतवे नमः। रघुवंशविवर्धनाय नमः। मधुनाथाय नमः। रामचन्द्राय नमः। रामभद्राय नमः। रघुप्रियाय नमः। अनन्तकीर्तये नमः। पुण्यात्मने नमः। पुण्यश्लोकैकभास्कराय नमः। कौशलेन्द्राय नमः। परमात्मने नमः। सेव्याय नमः। दशरथात्मजाय नमः। लक्ष्मणाय नमः। भरताय नमः। शत्रुघ्नाय नमः। व्यूहविग्रहाय नमः। विश्वामित्रप्रियाय नमः। दान्ताय नमः। ताटकावधमोक्षाय नमः। वायव्यास्त्रिविनिक्षिप्तमारीचाय नमः। सुबदहुघ्न नमः। वृषध्वजधनुभ्रगप्राप्तसीतामहोत्सवाय नमः। सीतापतये नमः। भृगुपतये नमः। अयोध्यास्थमहाभोगयुक्तलक्ष्मीविनोदकृत्यवृते नमः। कैकेयीवाक्कर्त्रे नमः। पितृवाक्परिपालकाय नमः। वैराग्यबोधकाय नमः। अनन्यसात्त्विकमस्थानबोधकाय नमः। अहल्यादुःखहारिणे नमः। गुहस्वामिने नमः। सलक्ष्मणाय नमः। चित्रकूटप्रियस्थानाय नमः। दाण्डकारण्याय पावनाय नमः। शरभड्गसुतीक्ष्णादिपूजिताय नमः। अगस्त्यभाग्यभुवे नमः। ऋषिसम्प्रातिथकृतये नमः। विराधवधपण्डिताय नमः। छिन्नशूर्पनखानाशाय नमः। खरदूषणघातकाय नमः। एकबाणहतनेकसहस्रबलराक्षसाय नमः। मारीचघातिने नमः। नियतसीतासबन्धशोभनाय नमः। सीतावियोगव्यग्रहाय नमः। जटायुवधमोक्षदाय नमः। शरीपूजिताय नमः। भक्तहनुमन्तप्रमुखावृत्ताय नमः। दुन्दुभ्यसीप्रहरणाय नमः। सप्ततालविभेदनाय नमः। सुग्रीवराज्यदाय नमः। वालिघातिने नमः। सागरशोषणाय नमः। सेतुबन्धकर्त्रे नमः। विभीषणहितप्रदाय नमः। रावणादिशिरच्छेदिने नमः। राक्षसध्वजनाशनाय नमः। सीताभयप्रदात्रे नमः। पुष्पकामगणोत्सुकाय नमः। अयोध्यापतये नमः। अत्यन्तसर्वलोकसुखदाय नमः। मथुरापुरनिमात्रे नमः। सुकृतज्ञानस्वरूपपदाय नमः। जनकज्ञानगम्याय नमः। एलान्तप्रकटश्रुतये नमः। हैहयातक्राय नमः। रामाय नमः। दृष्टाशत्रविनाशकाय नमः। सोमवंशहितैकात्मने नमः। यदुवंशविवर्धनाय नमः। परब्रह्मावताराय नमः। केशवाय नमः। क्लेशनाशनाय नमः। भूमिभारावतारणाय नमः। भक्तार्थाखिलमानसाय नमः। सर्वभक्तनिरोधात्मने नमः। लीलानन्तनिरोधकृत नमः। भूमिष्ठपरमानन्दाय नमः। देवकीशुद्धिकारणाय नमः। वसुदेवज्ञाननिष्ठसञ्जीवनिवारकाय नमः। सर्ववैराग्यकरणाय नमः। स्वलीलाधारसाधकाय नमः। मायाज्ञानप्रणत्रे नमः। शेषसम्भारसंवृत्तये नमः। भक्तक्लेशपरिज्ञात्रे नमः। भक्तक्लेशनिवारणतत्पराय नमः। भक्तक्लेशनिवारणतत्पराय नमः। आवष्टिवसुदेवशाय नमः। देवकीगर्भभूषणाय नमः। पूर्णतेजोमयाय नमः। पूर्णाय नमः। कंसधृष्यप्रतापवते नमः। विवेकज्ञानदात्रे नमः। ब्रह्माद्यखिलसंस्तुताय नमः। सत्याय नमः। जगत्कल्पतखे नमः। नानारूपविमोहनाय नमः। भक्तिमार्गप्रतिष्ठात्रे नमः। विद्रन्मोहप्रवर्तकाय नमः। मूलकाय गुणद्रष्ट्रे नमः। नयनान्दभाजनाय नमः। वसुदेवसुखाब्धये नमः। देवकीनयनामृताय नमः। पितृमातृस्तुताय नमः। पूर्वसर्ववृत्तान्तबोधकाय नमः। गोकुलागतिलीलाप्तवसुदेवकरास्थतये नमः। सर्वेस्त्वप्रकटनाय नमः। सर्वतत्त्वप्रकटनाथ नमः। मायाव्यत्यकारकाय नमः। ज्ञानमोहितदुष्टेशाय नमः। प्रपञ्चारमृतिकारणाय नमः। यशोदानन्दाय नमः। नन्दभाग्यभुवे नमः। नन्दप्रियाय नमः। नन्दसुतवे नमः। यशोदायाः स्तनधयाय नमः। पूतनासुपयःपात्रे नमः। मुग्धभावसुन्दराय नमः। सुन्दरीहृदात्रदाय नमः। गोपीमन्त्राभिमन्त्रिताय नमः। गोपालस्वरसूक्ते नमः। शकटासुखण्डनाय नमः। व्रजनानन्दिने नमः। नन्दभाग्यमहोदयाय नमः। तृणावर्तवधोत्साहाय नमः। यशोदाध्यानविग्रहाय नमः। बलभद्रप्रियाय नमः। कृष्णाय नमः। सङ्कर्षणसहायते नमः। रामानुजाय नमः। वासुदेवाय नमः। गोष्ठगणगतिप्रियाय नमः। किळिकनीरवभालज्ञाय नमः। वत्सुपुच्छावलम्बनाय नमः। नवनीतप्रियाय नमः। गोपीमोहसंसारनाशकाय नमः। गोपबालकौ नमः। चौर्यविद्याविशारदाय नमः। क्षणलीलास्य माहात्म्यज्ञानबोमधकाय नमः। क्षणप्रीतिकर्त्रे नमः। दधिभाण्डविभेदन नमः। दामोदराय नमः। भक्तवंशाय नमः। यमलार्जुनभञ्जनाय नमः। बृहदन्महास्वर्याय नमः। वृन्दावनगतिप्रियाय नमः। वत्सघातिने नमः। बलिकेलये नमः। बाललीलापरायणाय नमः। प्रोत्साहजनकाय नमः। प्रोत्साहजनकाय नमः। आधारसुरनिषूदनाथ नमः। व्यालमोक्षप्रदाय नमः। पुष्टाय नमः। ब्रह्ममोहविवर्धनाय नमः। अनन्तमूर्तये नमः। सर्वात्मने नमः। जगत्स्थावरकृतये नमः। ब्रह्ममोहकर्त्रे नमः। स्तुत्याय नमः। आत्मने नमः। सदा प्रियाय नमः। पौगण्डलीलाभिरतये नमः। गोचारणपरायणाय नमः। वृन्दावनलतगुल्मवृक्षरूपनिरूपकाय नमः। नादब्रह्मप्राकटनाय नमः। वयप्रतिकृतिस्वनाय नमः। बहिर्नृत्यानुकरणाय नमः। गोपालनुकृतिस्वनाय नमः। सदाचारप्रतिष्ठात्रे नमः। बलश्रमनिराकृतये नमः। तुरुमूलकृताशेतलशायिने नमः। सखीस्तुत्याय नमः। गोपालसेवितपदाय नमः। श्रीलालितभुजाय नमः। गोपसम्प्रार्थितफलादाननाशितसायपे नमः। कालीयफणिमाणिक्यरञ्जितशाम्बुजाय नमः। दृष्टिसज्जीविताशेषगोगोपगोपिकाप्रियाय नमः। लीलाशम्पितदावाग्ने नमः। प्रलम्बवधपण्डिताय नमः। दावाग्न्यावृतगोपालदृष्ट्याच्छादनवह्निपाय नमः। वर्षाशरभूतिश्रिये नमः। गोपीकामप्रबोधकाय नमः। गोपीरत्नस्तुताशेषवेणुवाद्यविशारदाय नमः। कात्यायनीव्रतव्याजस्तुतवृन्दावनाधिपाय नमः। गोपक्षुच्छान्तिसंव्याजविप्रभार्याप्रसादकृते नमः। हेतुप्राप्तेन्द्रयागस्वकार्यगोसवबोधकाय नमः। शैलरूपकृताशेषरसभोगसुखावहाय नमः। लीलागोवर्धनोद्वारपालितस्वव्रजप्रियाय नमः। गोपस्वच्छन्दलीलार्थगर्गावाक्यार्थबोधकाय नमः। इन्द्रघेनुस्तुतिप्राप्तगोविन्देन्दाभिधानवते नमः। व्रताधिधर्मसंस्कतनन्दक्लेशविनाशकाय नमः। नन्दादिगोपमात्रेष्टवैकुण्ठगतिदायकाय नमः। वेणुवादस्मरक्षोभमन्तगोपीविमुक्तिदाय नमः। सर्वभावप्राप्तगोपीसुखसंवर्धनक्षमाय नमः। गोपीगर्वप्राणशार्यतिरोधानसुखप्रदाय नमः। कृष्णभावव्याप्तविश्वगोपीभावितवेषधृशे नमः। राधाविशेषसम्भोगप्रासः दोषनिवारकाय नमः। परमप्रीतिसुड्गीतसर्वाद्भुतमहागुणाय नमः। मानापनोदनाकन्दगोपीदृष्टिमहोत्साहाय नमः। गोपीव्याप्तसर्वाङ्गाय नमः। स्त्रीसम्भाषाविशारदाय नमः। रसोत्सवमहासौख्यगोपीसम्भोगारसाय नमः। जलस्थलरतिव्याप्तगोपीदृष्ट्याभिपूजिताय नमः। सकस्त्राणप्रेक्षकामे मुक्तिद्राविवर्धनाय नमः। सुदर्शनमहासर्पग्रस्तनन्दविमोचकाय नमः। गीतामोहितगोपीघुषे नमः। शङ्खचूडविनाशकाय नमः। गुणसङ्गीतसन्तुष्टगोपीसंसारविस्मृतये नमः। अरिष्टमथनाय नमः। दैत्यबुद्धिव्यामोहकारकाय नमः। केशिध्यातिने नमः। नारदेष्टाय नमः। व्योमसुरविनाशकाय नमः। अक्रूरभक्तिसरान्धपादरेणवे नमः। स्थावरोह शुद्धात्मने नमः। गोपीमानसंहारकाय नमः। हृदसन्दशिताशेषवैकुण्ठकुरस्तुताय नमः। मथुरागमनोत्साहाय नमः। मथुराभाग्यभाजनाय नमः। मथुरानगरीशोभादर्शनोत्सुकक्रमानसाय नमः। दृष्टरजध्यातिने नमः। वायकार्चितविग्रहाय नमः। वस्त्रमालासुशोभाङ्गाय नमः। कुब्जालेपनभूषिताय नमः। कुब्जासुरपकर्त्रे नमः। कुब्जारतिवरप्रदाय नमः। प्रसादरूपसन्तुष्टहरकोदण्डखण्डनाय नमः। शकलाहतसप्तधनरक्षसैनिकाय नमः। जाग्रस्वप्रभयव्याप्तमृत्युलक्षणबोधकाय नमः। मथुरामल्लाय नमः। ओजस्विने नमः। मल्लयुद्धविशारदाय नमः। सद्यकुवलयापीडघातिने नमः। चाणूरमर्दनाय नमः। लीलाहतमहामल्लाय नमः। शलतोषध्याकाय नमः। कंसान्तकाय नमः। जितामित्राय नमः। वसुदेवविमोचकाय नमः। ज्ञाततत्त्वपितृज्ञानमोहमृतावाङ्मयाय नमः। उग्रसेनप्रतिष्ठात्रे नमः। यादवाधिविनाशकाय नमः। नन्दादिसान्त्वनकराय नमः। ब्रह्मचर्यव्रते स्थिताय नमः। गुरुशुश्रूषापराय नमः। विद्यापारयित्रे नमः। सान्दीपमृतात्पत्ते दात्रे नमः। कालान्तकादिजिते नमः। गोकुलाश्वासनपराय नमः। यशोनन्दपोषकाय नमः। गोपिकाविरहव्याजमनोगविरतिप्रदाय नमः। सम्मोदभ्रमरवाचे नमः। गोपिकामोहनशकाय नमः। कुब्जारतिप्रदाय नमः। अक्रूरपवित्रीकृतभूगृहाय नमः। पृथादुःखप्रणेत्रे नमः। पाण्डवानां सुखप्रदाय नमः। जरासन्धमानितसैन्यघातिने नमः। विचारकाय नमः। यवनव्याप्तमथुराजनदत्तकुशत्यलये नमः। द्वारकान्दभूतनिर्माणविस्मापितसुरासुराय नमः। मनुष्यमात्रभोगार्थभूम्यानीतेन्द्रवैभवाय नमः। यवनव्याप्तमथुरानिर्गमानन्दविग्रहाय नमः। मुचुकुन्दमहाभोगयवनप्राणदर्पदये नमः। मुचुकुन्दस्तुताशेषगुणकर्ममहोदयाय नमः। फलप्रदानसन्तुष्टये नमः। जन्मान्तरितमोक्षदाय नमः। शिवब्राह्मणज्ञापजयभीतिभावनाय नमः। प्रवर्षणप्रार्थिताग्निदानपुण्यमहोत्सवाय नमः। रुक्मिणीरमणाय नमः। कामप्रीतये नमः। प्रद्युम्नभावनाय नमः। स्यमन्तकमणिव्याजप्राप्यजाम्बवतीपतये नमः। सत्यभामाप्राणपतये नमः। कालिन्दीरतिवर्धनाय नमः। मित्रविन्दापतये नमः। सत्यापतये नमः। वृषनिषूदनाय नमः। भद्रावाब्जितभर्त्रे नमः। लक्ष्मणावर्णामाय नमः। इन्द्रादिपार्थितवधानरकासुरसूदनाय नमः। मुरारये नमः। पीठहन्त्रे नमः। ताम्रदिप्राणहाराय नमः। षोडशत्रिसहस्रेशाय नमः। छत्रकुण्डलदानकृते नमः। पारिजातापहरणाय नमः। देवेन्द्रमदनाशकाय नमः। रुक्मिणीसमसर्वस्त्रीसाध्यभोगरतिप्रदाय नमः। रुक्मिणीपदिहासोकितवाकितरापेधानकारकाय नमः। पुत्रपौत्रमहाभाग्यगृहधर्मप्रवर्तकाय नमः। शम्बरत्निकसपुत्रविवाहहतरुक्मिकाय नमः। उषापहतपौत्रक्षये नमः। बाणबाहुनिवारकाय नमः। शीतज्वरभयव्याप्तज्वरसस्तरुषड्गुणाय नमः। शङ्करप्रतियोद्ध नमः। द्वन्द्वयुद्धाविशारदाय नमः। नृपपापभर्त्रे नमः। ब्रह्मस्वगुणादोषदशे नमः। विष्णुभक्तिविरोधकब्रह्मस्वनिवारकाय नमः। बलभद्राहितगुणाय नमः। गोकुलप्रीतिदायाय नमः। गोपीस्नेहैकनिलयाय नमः। गोव्यप्राणस्थितिप्रदाय नमः। वाक्यातिगामियनुमाहलाकर्षणवैभवाय नमः। पौण्ड्रकत्यजितस्पर्धाय नमः। काशीराजविभेदनाय नमः। काशीनिन्दाहकरणाय नमः। शिवभस्मप्रदायकाय नमः। द्विविधप्राणघातिने नमः। कौरवखर्वगर्वनुमदे नमः। लाडगकुष्टनगरीसविग्राखिलनागराय नमः। प्रपन्नभयदाय नमः। साम्बप्राप्तिसन्मानभाजनाय नमः। नारादान्विष्टचरणाय नमः। भक्तविक्षेपनाशकाय नमः। सदाचारैकनिलयाय नमः। सुधर्माध्यासितासनाय नमः। जरासन्धावध्ये ऋणज्ञापितकर्मणाय। जितक्लेशाय नमः। मंत्रयुद्धवादी वाक्योक्त प्रकारे कपरायणाय नमः। राजसूर्यादिमुखकृते नमः। साम्प्रार्थिसहायकृते नमः। इंद्रप्रस्थ प्रयाणार्थ महत्समारंभार सम्मुक्तये नमः। इंद्रप्रस्थ प्रयाणार्थ महत्स समारंभ संभूतये नमः। जरासंध व्याजमोचिताशे भूमिपाय नमः। सन्मार्गबोधकाय नमः। यज्ञक्षिति निवारणतत्पराय नमः। शिशुपालहति व्याज जयशापविमोचकाय नमः। दुर्योधनाभिमानादि शोषबाण वृकोदराय नमः। महादेव वर प्राप्त पुरशल्व विनाशकाय नमः। दान्तवक्रवध व्याज विजया धौन्दनाशकाय नमः। विदुरथ प्राणहर्त्रे नमः। न्यस्तशस्त्र स्त्री विग्रहाय नमः। उपधर्म विलिप्ताडगर सूतधातिने नमः। वरप्रदाय नमः। बल्वल प्राणहरण पालित श्रीश्रुतिक्रियाय नमः। सर्वतीर्थाटन सार्थतीर्थयात्रा विशारदाय नमः। ज्ञानक्रिया विभेदेष्ट फलसाधन तत्पराय नमः। सार्थ्यादिक्रिया कर्त्रे नमः। भक्तवश्यत्वबोधकाय नमः। सुदामा भार्यार्थ भूम्यनितेन्द्र वैभगाय नमः। रविग्रह निमित्ताप्त कुरुक्षेत्रे कपावनाय नमः। नृग गोपी समरस्तस्त्री पावनार्थ किलिक्रयाय नमः। ऋषि मार्ग प्रतिष्ठात्रे नमः। वसुदेव मखप्रियाय नमः। वसुदेव ज्ञानदात्रे नमः। देवकी पुत्रदायकाय नमः। अर्जुन स्त्री प्रदात्रे नमः। बहुला स्वरूपदाय नमः। श्रुत देवेष्टदात्रे नमः। सर्वश्रुति निरूपिताय नमः। महादेवाध्यत्री श्रेष्ठाय नमः। भक्तिलक्षण निर्णयाय नमः। वृकग्रस्ते शिवत्रात्रे नमः। नानावाक्य विशारदाय नमः। नरगर्व विनाशार्थ हत ब्राह्मण बालकाय नमः। लोकालोक परस्थान स्थित बालकदायकाय नमः। द्वारकास्थ महाभोग नानास्त्री रतिवर्धनाय नमः। मनस्तिरोधान कर्त्रे नमः। व्याघ्र स्त्री चित्त भाविताय नमः। स्त्रीरोधान कृतव्यग्र स्त्री चित्त भाविताय नमः। मुक्तलीला विहरणाय नमः। मौसल व्याज संहेतय नमः। श्री भागवत धर्माधिबोधकाय नमः। भक्तिनीतिकृते नमः। उद्धविज्ञानदात्रे नमः। पगच विषातघा गुरवे नमः। आचार भक्ति मृत्यादिवकर्त्रे नमः। शब्दोटभ्यवस्थितये नमः। हंसाय नमः। धर्मप्रवक्त्रे नमः। सनकाद्युपदेशकृते नमः। भक्तिसाधनवक्त्रे नमः। योगसिद्धिप्रदायकाय नमः। नानाविभूतित्रे नमः। शुद्ध धर्मावबोधकाय नमः। मार्गत्रयाविभेदात्मने नमः। नानाशङ्कानिवारकाय नमः। भिक्षुगीतप्रवक्त्रे नमः। शुद्धसाङ्ख्यप्रवर्तकाय नमः। मनोगुणविशेषात्मने नमः। ज्ञापकोकतपुरूरवसे नमः। पूजाविधिप्रवक्त्रे नमः। सर्वसिद्धान्तबोधकाय नमः। वधूस्वमार्गवक्त्रे नमः। स्वार्थनगतिबोधकाय नमः। यादवाडोपहर्त्रे नमः। सर्वाश्रयगतिक्रियाय नमः। कालधर्मविभेदार्थ वर्णनाशनत तत्पराय नमः। बुद्धाय नमः। गुप्तार्थवक्त्रे नमः। नानाशस्त्रविद्यायकाय नमः। नष्टधर्मा मनुष्यादि लक्षणज्ञापनोत्सुकाय नमः। आयैषकगतिज्ञात्रे नमः। कल्कये नमः। कलिमपापध्ये नमः। शास्त्रवैराग्यसम्बोधाय नमः। नानाप्रलयबोधकाय नमः। विशेषतः शुकव्याजपरीक्षितज्ञानबोधकाय नमः। सुखेष्टगतिरूपात्मने नमः। परीक्षिदेहमोक्षदाय नमः। शब्दरूपाय नमः। नादरूपाय नमः। वेदरूपाय नमः। विबोधनाय नमः। व्यासाय नमः। शाखाप्रवक्त्रे नमः। पुराणार्थप्रवर्तकाय नमः। मार्कण्डप्रसन्नात्मने नमः। वटपत्रपुटेशनाय नमः। मायाव्याप्तमोहदुशान्तिप्रवर्तनाय नमः। महादेवस्वरूपाय नमः। भक्तिदात्रे नमः। कृपानिधये नमः। आदित्यान्तर्गताय नमः। आदित्यान्तर्गताय नमः। कालाय नमः। द्वादशात्मने नमः। सुपूजिताय नमः। श्रीमद्भागवतरूपाय नमः। सर्वार्थफलदायकाय नमः। समाप्तेयं श्रीपुरुषोत्तमसहस्रनामावलिः। नमः पार्वते पतये हर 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 મહાદેવ। તો મિત્રો, આ હતા ભગવાન શ્રી પુરુષોત્તમના પવિત્ર એવા સહસ્ત્રનામ, જે શ્રીમદ ભાગવત પુરાણમાંથી લેવામાં આવ્યા છે. ભગવાનના બાકીના 75 નામ બીજા અન્ય પુરાણો અને પુસ્તકોમાંથી લેવામાં આવ્યા છે. મિત્રો, પુરુષોત્તમ માસ દરમિયાન આ પવિત્ર નામોનું પઠન અને શ્રવણ કરવાથી અધિકમાં અધિક ફળ મળે છે અને ઘરમાં સુખ, શાંતિ અને સમૃદ્ધિ આવે છે. મુખ્યત્વે મનની શાંતિ મળે છે અને ભગવાનના વધુ સમીપ હોવાની અનુભૂતિ થાય છે. મિત્રો, આપના સુખકર્તા ચેનલ પર પુરુષોત્તમ માસની પવિત્ર કથાઓ પણ મૂકવામાં આવી છે. આશા છે કે આપ તેને જરૂરથી સાંભળશો. આપ સૌને અમારો આ વિડીયો ગમ્યો હોય તો પ્લીઝ લાઇક, શેર અને સબસ્ક્રાઈબ જરૂર કરજો. અમારી કોઈ ભૂલ હોય તો કમેન્ટમાં જરૂરથી જણાવશો. પુરુષોત્તમાય નમઃ. ઓમ શ્રી ગુરુદેવ દત્ત.